वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरे पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृत आचार्यः अहमस्मि। अद्य न बहुव्रीहौ इति सूत्रमधिकृत्य मया अध्याप्यते। न बहुव्रीहौ इति द्विपदं सूत्रमिदं बहुव्रीहौ चिकीर्षिते सर्वनामसंज्ञा न स्यात् इति सूत्रस्य अर्थः। त्वकं पिता यस्य सः त्वत्कपितृकः, अहकं पिता यस्य सः मत्कपितृकः इति सर्वनामसंज्ञा निषेधस्य उदाहरणम्। महाभाष्ये प्रियविश्वाय इत्यत्र प्रकृतसूत्रेण सर्वनामसंज्ञा निषेधः प्रवर्तते इत्युक्तम्। अत्र काचन आशंका जागर्ति। बहुव्रीहौ सर्वनामसंख्ययोरुपसंख्यानम् इत्युक्तत्वात् विश्वप्रियाय इति भाव्यं किल इत्युक्तौ इदं तर्हि द्व्यन्याय त्र्यन्याय इत्युदाहरणं दत्तम्। इदं चाप्युदाहरणं प्रियविश्वाय इत्युक्तं। वा प्रियस्य इति प्रियशब्दस्य पूर्वनिपातः भवति इति। अन्ते सूत्रप्रत्याख्यानं कृतं महाभाष्यकारैः। अकच्स्वरौ तु कर्तव्यौ प्रत्यङ्गं मुक्तसंशयम् इति। अनेन किं ज्ञायते? इदं सूत्रं नावश्यकम्। त्वकं पिता यस्य सः इत्यादि विग्रहे युष्मद्सु पितृसु इति अलौकिक विग्रहे अकच् प्रत्ययः इष्टः त्वकत्पितृकः मकत्पितृकः इत्याद्येव साधु। विश्वप्रियाय इत्यत्र च स्वरः भवति। एवञ्च इदं सूत्रं प्रत्याख्यातम् अन्ते महाभाष्ये। एते अस्य पाठस्य मुख्याः अंशाः भवन्ति। इदानीम् अस्य पाठस्य उपोद्घातः संग्रहेण मया उच्यते। न बहुव्रीहौ न बहुव्रीहौ इति पदच्छेदः। सर्वादीनि सर्वनामानि इति सूत्रात् सर्वनामानि इत्यनुवर्तते। बहुव्रीहौ इति विषयसप्तमी। बहुव्रीहौ चिकीर्षिते सर्वनामसंज्ञा न स्यात् इति सूत्रस्य अर्थः। त्वकं पिता यस्य सः इति लौकिकविग्रहे युष्मद्सु पितृसु इति अलौकिकविग्रहे न बहुव्रीहौ इति प्रकृतसूत्रेण युष्मच्छब्दस्य सर्वनामसंज्ञा निषेधात् अव्ययसर्वनाम्नाम् अकच् प्राक्टेः इति सूत्रेण अकच् प्रत्ययः न भवति, किन्तु अज्ञाते इत्यादि सूत्रेण तत्र कप्रत्यये युष्मद् का पितृ इति जाते तत्र प्रत्ययोत्तरपदयोश्च इति सूत्रेण त्वादेशे त्वत्कपितृकः इति रूपं भवति। एवम् अहकं पिता यस्य सः इति विग्रहेपि अस्मद् पितृ इत्यवस्थायां तत्रापि अस्मद् इत्यस्य सर्वनामसंज्ञा निषेधात् अकच् प्रत्ययः न भवति, किन्तु कप्रत्यये एव भवति। मत्कपितृकः इति रूपं भवति। इदम् उदाहरणम्। प्रियविश्वाय इत्यत्रापि प्रकृतसूत्रेण सर्वनामसंज्ञा निषेधः प्रवर्तते। विश्वशब्दस्य सर्वनामसंज्ञा निषेधात् प्रियविश्वस्मै इति अनिष्टं रूपं न भवति, किन्तु प्रियविश्वाय इत्येव रूपं भवति। एतदुपरि आशंका वर्तते। अयि भोः, बहुव्रीहौ सर्वनामसंख्ययोरुपसंख्यानमित्यस्ति। सर्वनाम्नः विश्वशब्दस्य पूर्वनिपातेन भाव्यं विश्वप्रियाय इति वक्तव्यं किल इत्युक्तौ भाष्यकारैः उक्तम् इदं तर्हि द्व्यन्याय
त्र्यन्याय द्वौ अन्यौ यस्य सः द्व्यन्यः त्रयः अन्ये यस्य सः त्र्यन्यः आभ्यां शब्दाभ्यां ये प्रत्यये न बहुव्रीहौ इति सूत्रेण सर्वनाम संज्ञा निषेधात् द्व्यन्यस्मै इति अनिष्टं रूपं न भवति त्र्यन्यस्मै इति अनिष्टं रूपं न भवति किन्तु द्व्यन्याय त्र्यन्याय इति रूपं भवति। अनन्तरं भाष्यकारैः इदमुक्तम् इदं चाप्युदाहरणं प्रियविश्वाय अत्र वा प्रियस्य इति सूत्रेण प्रियशब्दस्य पूर्वनिपातो भवति। अपि च भाष्यकारैः इदमुक्तं सर्वत्र सर्वाद्यन्तस्यैव बहुव्रीहेः प्रतिषेधेन भवितव्यम् इति नास्ति नियमः असर्वाद्यन्तस्यापि भवितव्यम् इति भाष्यकारैः उक्तम्। अर्थात् यत्र पूर्वपदं सर्वादिगण पठितं वर्तते तत्रापि अयं सर्वनामसंज्ञा निषेधः प्रवर्तते इति अस्य वचनस्य आशयः। अतएव त्वकम्पिता यस्य सः इत्यत्र अवयवभूतस्य युष्मद्दित्यस्य सर्वनामसंज्ञा नास्ति। एवं अहकम्पिता यस्य सः इति विग्रहे अवयवभूतस्य अस्मद्दित्यस्य सर्वनामसंज्ञा नास्ति। अतः तत्र उभयत्र त्वत्कपितृकः मत्कपितृकः इति रूपद्वयमेव भवति। इदानीं किमुक्तं युष्मद् सु पितृसु इत्यवस्थायां न बहुव्रीहौ इति निषेधप्रवृत्तेः अत्र अकच् प्रत्ययः अव्यय सर्वनाम्नाम् अकच् प्राक्टेः इति सूत्रेण अकच् प्रत्ययः न भवति इत्युक्तम्। इदानीम् अयं प्रश्नः अयि भोः असिद्धं बहिरङ्गम् अन्तरङ्गे इत्यस्ति अकच् प्रत्ययः अन्तरङ्गशास्त्रं न बहुव्रीहौ इति बहिरङ्गशास्त्रम् अतः अयम् अन्तरङ्गः अकच् बहिरङ्गं न बहुव्रीहौ इति शास्त्रं बाधते। अतः कथमत्र न बहुव्रीहौ इति सूत्रेण निषेधप्रवृत्तिः इति अत्रेदं समाधानम् अन्तरङ्गानपि विधीन् बहिरङ्गो विधिर्बाधते इति। वस्तुतः अन्तरङ्गानपि विधीन् बहिरङ्गो लुग्बाधते इत्यस्ति परन्तु भाष्ये अन्तरङ्गानपि विधीन् बहिरङ्गो विधिर्बाधते इत्यस्य व्याख्यानम् एवं कर्तव्यम् बहिरङ्गोपि सर्वः बहिरङ्गः इति नास्ति अर्थः बहिरङ्गोपि समासाश्रय विधिः अन्तरङ्गं बाधते इति सामान्यापेक्षं ज्ञापकम् इति। अत्र प्रत्ययोत्तरपदयोश्च इति सूत्रे उत्तरपदग्रहणं ज्ञापकम् इति तत्र निरूपितमस्ति अस्यां परिभाषायाम्। एवं किमुक्तम् अनन्तरम् इत्युक्तौ असर्वाद्यन्तस्यापि प्रतिषेधः सूत्रोपारूढ एव अस्ति तादर्थ्यात् ताच्छब्द्यं बहुव्रीहि अर्थानि पदानि बहुव्रीहिः। अतः अलौकिक विग्रहवाक्यमपि बहुव्रीहिः तादर्थ्यात् इति कृत्वा तत्रापि अयं सर्वनामसंज्ञा निषेधः प्रवर्तते इत्युक्तम्। अनन्तरं भाष्यकारैः सूत्रमिदं प्रत्याख्यातम् अकच् स्वरौ तु कर्तव्यौ प्रत्यङ्गं मुक्तसंशयम् इति। अतः त्वकम्पिता यस्य सः अहकम्पिता यस्य सः इति लौकिकविग्रहे युष्मद्सु पितृसु अस्मद्सु पितृसु इत्यवस्थायाम् अकच् प्रत्ययः इष्ट एव त्वकत्पितृकः इत्याद्येव साधु। एवं विश्वप्रियाय इत्यत्रापि विश्वशब्दस्य स्वरः सर्वनामसंज्ञा प्रयुक्तः स्वरः सिद्ध्यति इति तत्र भाष्यकारैः उक्तं सूत्रमिदं प्रत्याख्यातम्। अन्ते प्रतिषेधभूतपूर्वस्योपसंख्यानम् इति बहुव्रीहि भिन्नस्य सर्वनामसंज्ञा प्रतिषेधसिद्ध्यर्थम् इदं वार्तिकम्। आढ्यो भूतपूर्वः आढ्यपूर्वाय देहि इति प्रयोगः अत्रापि सर्वनामसंज्ञा प्रतिषेधः वक्तव्यः इति। अनन्तरम् उक्तम् अत्र सर्वनामसंज्ञा प्रतिषेधः नैव वक्तव्यः नोपसंख्यानं कुतः व्यवस्थायामिति वचनात्।
पूर्वपरावर दक्षिणोत्तरापराधराणि व्यवस्थायाम् असंज्ञायाम् इत्युक्तम्। व्यवस्थायामेव सर्वनाम संज्ञा विहिता। अतः अत्र आढ्यो भूतपूर्वः आढ्यपूर्वः तस्मै आढ्यपूर्वाय देहि इत्यत्र सर्वनाम संज्ञायाः प्राप्तिरेव नास्ति। अतः अत्र सर्वनाम संज्ञा निषेधः नैव वक्तव्यः इति एते विषयाः अस्मिन् सूत्रे महाभाष्ये प्रतिपादिताः वर्तन्ते। प्रथमतः न बहुव्रीहौ इति सूत्रस्य सामान्यरूपेण सिद्धान्तकौमुदीं स्वीकृत्य अर्थः मया विव्रियते। तत्र बहुव्रीहौ इति विषयसप्तमी स्वीकृता। बहुव्रीहौ सर्वनाम संज्ञा न भवति इति नार्थः। कुतः इत्युक्तौ बहुव्रीहौ यदन्तर्भूतं घटकं वा पदं भवति तस्य अर्थः उपसर्जनीभूतः। संज्ञोपसर्जनीभूतास्तु न सर्वादयः इत्यनेनैव निषेधः सिद्ध्यति। अतः तत्र विषयसप्तमी इति उक्त्वा बहुव्रीहौ चिकीर्षिते सर्वनाम संज्ञा न स्यात् इति तत्र उक्तम्। प्रियविश्वाया इत्यादौ उपसर्जनत्वादेव निषेधसिद्धेः बहुव्रीहौ सर्वादीनि सर्वनामानि स्युः इति अर्थः नोक्तः सिद्धान्तकौमुद्याम्। एवञ्च इयं विषयसप्तमी इति कृत्वा समासात् प्रागेव प्रक्रियावाक्ये तत्र सर्वनाम संज्ञा प्रतिषिध्यते। कुत्र? त्वकम्पिता यस्य सः त्वत्कपितृकः, अहकम्पिता यस्य सः मत्कपितृकः। तत्र युष्मदुसु पितृसु इत्यवस्थायाम् अस्मदुसु पितृसु इत्यवस्थायाञ्च अलौकिक विग्रहवाक्ये युष्मदस्मदोः सर्वनाम संज्ञा प्रतिषेधात् अव्यय सर्वनाम्नाम् अकच् प्राक्टेः इति सूत्रेण अकच् प्रत्ययः न प्रवृत्तः, किन्तु अज्ञाते इत्यादि सूत्रेण कप् प्रत्ययः एव प्रवृत्तः। अतः समासः कः भवति? त्वत्कपितृकः मत्कपितृकः इति रूपे भवतः। यदि सर्वनाम संज्ञा स्यात् तर्हि अलौकिक विग्रहवाक्ये अकचि प्रवृत्ते सति त्वकत्पितृकः मकत्पितृकः इति स्यात्। महाभाष्ये प्रियविश्वाया इति अस्य सूत्रस्य उदाहरणं दत्तम्। प्रियः विश्वः यस्य सः प्रियविश्वः तस्मै प्रियविश्वाया। सप्तमी विशेषणे बहुव्रीहौ इति प्रियशब्दस्य पूर्वनिपातः। प्रियविश्वशब्दात् चतुर्थी एकवचने प्रियविश्वाज्ञे इति स्थिते। यदि सर्वनाम संज्ञा स्यात् विश्वशब्दस्य तर्हि सर्वनाम्नस्मै इति सूत्रेण स्मायादेशेन भाव्यम्। प्रिय विश्वस्मै इति स्यात्, किन्तु न बहुव्रीहौ इति सूत्रेण सर्वनाम संज्ञा निषेधात् प्रिय विश्वाया इत्येव भवति, प्रिय विश्वस्मै इति न भवति। अत्र काचन शंका भवति। अयि भोः, न बहुव्रीहौ इति सर्वाद्यन्तस्य बहुव्रीहेः प्रतिषेधेन भवितव्यम्। न बहुव्रीहौ इति प्रतिषेधः कुत्र? सर्वाद्यन्तस्य बहुव्रीहेः। नायं सर्वाद्यन्त बहुव्रीहिः विश्वप्रियाया इति भवितव्यम्। कुतः? बहुव्रीहौ सर्वनाम संख्ययोर उपसंख्यानम् इति वार्तिकेन बहुव्रीहौ सर्वनाम संख्ययोः पूर्वनिपातः क्रियते। सर्वश्वेतः द्विशुक्लः इत्याद्युदाहरणम्। तत्र भवद्भिः किमुक्तं? सप्तमी विशेषणे बहुव्रीहौ इति सूत्रेण विशेषणीभूतस्य प्रियशब्दस्य पूर्वनिपातः इत्युक्तं, परन्तु तत्सूत्रं बाधित्वा अनेन वार्तिकेन सर्वनाम संख्ययोरुपसंख्यानम् इति वार्तिकेन सर्वनाम्नः विश्वशब्दस्यैव पूर्वनिपातः भवति। एवञ्च विश्वप्रियाया इति भवति किल,
विश्वप्रियाय इति भवति। अतः इदम् उदाहरणं कथं वा दातुं शक्यते? इदम् उदाहरणं भवितुं नार्हति। प्रियविश्वाय इति रूपं न भवति इति कृत्वा विश्वप्रियाय इत्येव भवति इति कृत्वा तत् यद्यपि उदाहरणं भवितुं नार्हति, न बहुव्रीहौ इति सूत्रस्य इति कृत्वा भाष्यकारैः एवम् उक्तम्, इदं तर्हि द्व्यन्याय त्र्यन्याय इत्युक्तम्। द्व्यन्यशब्दः त्र्यन्यशब्दः द्वौ अन्यौ यस्य सः द्व्यन्यः, त्रयः अन्ये यस्य सः त्र्यन्यः। तस्मात् चतुर्थी एकवचने द्व्यन्याङे त्र्यन्याङे इति स्थिते अत्र सर्वनामसंज्ञायां द्व्यन्यस्मै त्र्यन्यस्मै इति अनिष्टरूपाभ्यां भाव्यं, किन्तु न बहुव्रीहौ इति निषेधात् अत्र सर्वनामसंज्ञा न भवति। एवञ्च सर्वनामसंज्ञायाः निषेधात् ङेर्यः इति सूत्रेण यादेशे द्व्यन्याय त्र्यन्याय इत्येव भवति। अत्र एकशब्दस्य इति नास्ति, द्व्यन्य इति विषये त्र्यन्य इति विषये एकस्य द्विशब्दस्य संख्यावाचकत्वम्, अपरस्य अन्यशब्दस्य सर्वनामत्वम्। अतः सप्तमी विशेषणे बहुव्रीहाविति संख्यावाचकस्य पूर्वनिपातः कुतः? संख्यायाः संख्येयपरतन्त्रत्वात् संख्यावाचकस्य विशेषणत्वम् इति कृत्वा सप्तमी विशेषणे बहुव्रीहौ इति संख्यावाचकस्य पूर्वनिपातः कुतः इत्युक्तौ मया किमर्थम् इदम् उच्यते इत्युक्तौ बहुव्रीहौ सर्वनामसंख्ययोः उपसंख्यानम् इत्युक्तं किल। अत्र एकं संख्यावाचकम् अपरं सर्वनामवाचकम् इत्युक्तौ एवं संभावनीयम् अनयोः एकं विशेषणवाचकम् इत्यपि अस्माभिः संभावनीयम्। द्विशब्दः विशेषणशब्दः इति कृत्वा तस्य पूर्वनिपातः भवति, द्व्यन्यः त्र्यन्यः इति भवति। अत्र सर्वनामसंज्ञानिषेधः अनेन सूत्रेण प्रवर्तते। एतावत्पर्यन्तं किमुक्तं? द्वौ अन्यौ यस्य सः, त्रयः अन्ये यस्य सः इति विग्रहे अत्र संख्यावाचकस्य द्विशब्दस्य विशेषणीभूतत्वेन सप्तमी विशेषणे बहुव्रीहौ इति सूत्रेण पूर्वनिपातः इति किल अस्माभिरुक्तम्। अत्र अयं विचारः क्रियते, सर्वनामसंख्ययोरुपसंख्यानमिति वार्तिकेन सर्वनाम्नः संख्यावाचकस्य च पूर्वनिपातः उच्यते किल। अयि भोः, संख्यावाचकस्य पूर्वनिपातः किमर्थं वक्तव्यः? इदानीमेव संख्यावाचकस्य विशेषणत्वं प्रतिपादितं। सप्तमी विशेषणे बहुव्रीहौ इत्यनेनैव पूर्वनिपातः सिद्ध्यति। एवञ्च संख्यावाचकस्य सप्तमी विशेषणे बहुव्रीहौ इति सूत्रेणैव पूर्वनिपाते प्राप्ते सर्वनामसंख्ययोरुपसंख्यानम् इति सूत्रे पुनः संख्याग्रहणस्य ग्रहणं नियमार्थं भवति। सर्वनामसंख्ययोः सन्निपाते सर्वनाम्न एव पूर्वनिपातः भवति इति नियमः। एवञ्च द्व्यन्यः त्र्यन्यः इत्यत्र सर्वनाम्न एव पूर्वनिपातेन भाव्यं। द्व्यन्यः त्र्यन्यः इति रूपे अनुपपन्ने अन्यशब्दस्यैव पूर्वनिपातः कर्तव्यः। कथं? द्व्यन्याय त्र्यन्याय इति उदाहरणम् अस्य सूत्रस्य दातुं शक्यते इत्युक्तौ उच्यते महाभाष्ये, नैष दोषः मिथो अनयोः समासे संख्या पूर्वं शब्दपर विप्रतिषेधात् इति। तत्र मिथो अनयोः समासे अर्थात्
सर्वनाम्नः संख्या शब्दस्य समासः यत्र क्रियते तत्र संख्या पूर्वं संख्यावाचकं पदं पूर्वं प्रयोक्तव्यं कुतः शब्दपरविप्रतिषेधात् सर्वनाम संख्ययोरुपसंख्यानम् इति वार्तिके सर्वनाम शब्दः पूर्वं वर्तते संख्या शब्दः अनन्तरं वर्तते शब्दपरविप्रतिषेधः आश्रितः अत्र नाम अत्रापि विप्रतिषेधे परं कार्यम् इति सूत्रं स्वीकृत्य संख्यावाचकस्येव पूर्वनिपातः भवति सर्वनाम्नः पूर्वनिपातं बाधित्वा संख्यावाचकस्य पूर्वनिपातः भवति एवञ्च द्व्यन्यशब्दः साधुः त्र्यन्यशब्दः साधुः एवञ्च तस्मात् चतुर्थी एकवचने द्व्यन्याङ्गे त्र्यन्याङ्गे इति स्थिते अत्र सर्वनामसंज्ञा निषेधः न बहुव्रीहो इति सूत्रेण प्राप्तः भवति सिद्धः भवति ङे प्रत्ययस्य स्मै आदेशः न भवति द्व्यन्याय त्र्यन्याय इति रूपे भवतः न बहुव्रीहौ इति सूत्रस्य प्रियविश्वाय इत्यपि उदाहरणं भवति इति भाष्ये उक्तम् अयि भोः विश्वप्रियाय इति भवितव्यं बहुव्रीहौ सर्वनामसंख्ययोरुपसंख्यानम् इति वार्तिकेन विश्वशब्दस्य पूर्वनिपातः भवति कथं प्रियविश्वाय इत्युक्तौ भाष्ये इदं समाधानम् उक्तम् अयि भोः वाप्रियस्य इति वार्तिकमस्ति प्रियशब्दस्य विकल्पेन पूर्वनिपातः उच्यते गुणप्रियः प्रियगुणः इति रूपद्वयं भवति एवमेव अत्रापि विश्वशब्दस्य प्रियशब्दस्य च यत्र बहुव्रीसमासः कृतः तत्र अस्मिन् स्थले वाप्रियस्य इति सूत्रेण प्रियशब्दस्य विकल्पेन पूर्वनिपातः भवति प्रियविश्वाय विश्वप्रियाय इति रूपद्वयं भवति तत्र प्रियविश्वाय इत्यत्र सर्वनामसंज्ञा निषेधः न बहुव्रीहो इति सूत्रेण सिद्धः भवति प्रियविश्वस्मै इति रूपं न भवति अत्रेदं चिन्त्यते अयि भोः भवद्भिः इदं प्रष्टुं भवति संज्ञोपसर्जनीभूतास्तु न सर्वादयः इति वर्तते अत्र प्रियविश्वाय इत्यत्र विश्वशब्दः उपसर्जनशब्दः तेनैव वार्तिकेन प्रतिषेधः सिद्धः इत्युक्तौ इदं भवद्भिः मनसि स्थापनीयं संज्ञोपसर्जनप्रतिषेधः वार्तिककारमते सूत्रकारमते नास्ति सूत्रकारेण नोक्तम् अतः न बहुव्रीहो इति सूत्रेणैव प्रियविश्वाय इत्यत्र सर्वनामसंज्ञा निषेधः भवति इति भवद्भिः अवश्यं ज्ञातव्यम् इतः प्राक् भाष्ये एकं वाक्यमस्ति सर्वाद्यन्तस्य बहुव्रीहेः प्रतिषेधेन भाव्यमिति इदानीम् इदमुच्यते सर्वाद्यन्तस्यैव बहुव्रीहेः प्रतिषेधः नास्ति असर्वाद्यन्तस्यापि प्रतिषेधः भवति प्रयोजनं च वर्तते न बहुव्रीहो इति निषेधः यत्र सर्वादिशब्दाः पूर्वं समासे प्रयोज्यन्ते तत्रापि अस्य निषेधस्य प्रयोजनमस्ति त्वकं पिता यस्य सः इति विग्रहे त्वकत्पितृकः इति मा भूत् अहकं पिता यस्य सः इति विग्रहे मकत्पितृकः इति मा भूत् अत्र त्वकं पिता यस्य सः इति विग्रहे युष्मदसु पितृसु इत्यवस्थायाम् उभयत्र अलौकिकविग्रहवाक्ये अनेन सूत्रेण युष्मदस्मदोः सर्वनामसंज्ञा प्रतिषेधः कृतः अतः अव्यय सर्वनाम्नाम् अकच प्राक्टेः इति सूत्रेण अकच प्रत्ययः न भवति किन्तु कप्रत्यये एव भवति युष्मद्सु पितृसु इत्यवस्थायां कप्रत्यये प्रत्ययोत्तरपदयोश्च इति सूत्रेण तत्र मपर्यन्तस्य त्वादेशे अस्मच्छब्दस्य तु मादेशे किं भवति त्वत्कपितृकः मत्कपितृकः इति भवति अकचि प्रत्यये युष्मकद्सु अस्मकद्सु इति जाते तत्र समासे
किं भवति मपर्यन्तस्य युष्मु इत्यस्य अस्मु इत्यस्य त्वादेशे मादेशे च कृते किं भवेत् त्वा अकद् मा अकद् अतो गुणे सूत्रेण पररूपे त्वकत्पितृकः मकत्पितृकः इति स्यात्। अतः तत्र कप्रत्ययेनैव इष्टसिद्धिः अकच् प्रत्ययः मा भूत् इत्येतदर्थं तत्र सर्वनामसंज्ञानिषेध प्रवृत्त्यर्थं न बहुव्रीहो इति असर्वाद्यन्तस्यापि प्रतिषेधः इति उदाहरणमिदं दत्तम्। इदानीं किमुक्तं युष्मद्सु पितृसु इत्याद्यलौकिक विग्रहे युष्मदस्मदोः न बहुव्रीहो इति सर्वनामसंज्ञा निषेधात् अव्यय सर्वनाम्नाम् अकच् प्राक्टेः इति सूत्रेण अकच् प्रत्ययः न भवति इत्युक्तं किल। इदानीम् इदम् आशङ्क्यते युष्मद्सु पितृसु इत्यवस्थायां कार्यद्वयं प्राप्तम्। अव्यय सर्वनाम्नाम् अकच् प्राक्टेः इति सूत्रेण अकच् प्रत्ययः प्राप्तः, न बहुव्रीहो इति सूत्रेण सर्वनामसंज्ञा निषेधश्च प्राप्तः। अनयोर्मध्ये अकच् शास्त्रम् अन्तरङ्गशास्त्रं, तत्र शास्त्रान्तरं न बहुव्रीहो इति सर्वनामसंज्ञा निषेधशास्त्रं बहिरङ्गशास्त्रम्। असिद्धं बहिरङ्गमन्तरङ्गे इति शास्त्रेण इदम् अन्तरङ्गशास्त्रम् अकच् शास्त्रं न बहुव्रीहो इति निषेधं बाधते। बाधते इत्युक्तौ शास्त्रं तत् असिद्धं भवति। अतः प्रथमतः अव्यय सर्वनाम्नाम् अकच् प्राक्टेः इति अकचैव भाव्यम् इत्युक्तौ इदमुच्यते अन्तरङ्गानपि विधीन् बहिरङ्गो लुग्बाधते इति। वस्तुतः परिभाषा तादृशी अस्ति, महाभाष्ये तु अन्तरङ्गानपि विधीन् बहिरङ्गो विधिर्बाधते इत्युक्तम्। तत्र बहिरङ्गः विधिः इत्युक्तौ सर्वोऽपि विधिः इति नार्थः। समासाश्रयः यः बहिरङ्गः विधिः सः अन्तरङ्गं बाधते इत्यर्थः। अत्र समासाश्रय विधिः लुग् भवेत्, न बहुव्रीहो इति निषेधश्च भवेत्। अत्र च प्रत्ययोत्तरपदयोश्च इति सामान्येन ज्ञापकं वर्तते अस्यां परिभाषायां। तत्सूत्रस्थम् उत्तरपदग्रहणं ज्ञापकम्। तत्र तव नाथः त्वन्नाथः मम नाथः मन्नाथः इति प्रयोगः वर्तते। तत्र षष्ठी तत्पुरुष समासानन्तरं युष्मद् नाथा इति स्थिते अस्मद् नाथा इति स्थिते प्रत्ययोत्तरपदयोश्च सूत्रेण उत्तरपदे परे त्वादेशे मादेशे च त्वन्नाथः मन्नाथः इति रूपं भवति। त्वादेशः मादेशश्च मपर्यन्तस्य इति भवद्भिः ज्ञातव्यम्। युष्मद् शब्दे युष्मित्यस्य त्वादेशः, अस्मद् शब्दे अस्म इत्यस्य मादेशः, अनन्तरम् अद् इति अस्ति, तत् संयोज्य त्वन्नाथः मन्नाथः इति भवति। इदानीं युष्मद् ङस् नाथासु अस्मद् ङस् नाथासु इत्यवस्थायाम् अन्तरङ्गत्वात् प्रथमतः त्वादेशे मादेशे च कृते अनन्तरं सुब्बुलुकी त्वन्नाथः मन्नाथः इति रूपे सिद्धे उत्तरपदे त्वमादेश विधानं व्यर्थं स्यात्। व्यर्थं सत् उत्तरपदग्रहणं ज्ञापयति। अन्तरङ्गानपि विधीन् समासाश्रयः बहिरङ्गविधिः बाधते इति। एवञ्च प्रथमतः सुपोधातु प्रातिपदिकयोः इति सूत्रेण सुब्लुकी युष्मद्नाथ अस्मद्नाथ इत्यवस्थायां प्रत्ययपरकत्वाभावात्
त्वमादेशयोः अप्राप्तयोः तत्सिद्ध्यर्थम् उत्तरपदग्रहणं चरितार्थम्। एवञ्च अत्रापि न बहुव्रीहौ इति वैयधिकरण्येन सम्बन्धाश्रयणात् अंतरंगस्यापि निवृत्तिः भवति। एवञ्च इदम् अंतरंगशास्त्रं न बहुव्रीहौ इति निषेधशास्त्रम् अवश्यं बाधते इति शंका वर्तते। अंतरंगानपि विधीन् बहिरंगो विधिः बाधते इति किल वक्तम्। अत्र किंचित् वक्तव्यं। न बहुव्रीहौ इति सूत्र विषये तु सा परिभाषा न प्रवर्तते। बहुव्रीहौ सर्वनाम संज्ञा प्रतिषेध सामर्थ्यात् अंतरंगस्यापि अकचः निवृत्तिः भवत्येव। प्रियविश्वाया इत्यत्र न बहुव्रीहौ इति सूत्रं चरितार्थम् इति नैव वक्तव्यं। तत्र संज्ञोपसर्जनीभूतास्तु न सर्वादयः इति वचनेनैव संज्ञा प्रतिषेध सिद्धिः भवति। एवञ्च अत्र युष्मद्सु पितृसु इत्यादि अवस्थायाम् अंतरंगत्वेपि अकचः प्रवृत्तिः नैव भवति। किन्तु न बहुव्रीहौ इति शास्त्रेण सर्वनामसंज्ञा निषेध एव प्रवर्तते। इदानीम् असर्वाद्यन्तस्य विश्वप्रियाया इत्यादावपि अथवा युष्मद्सु पितृसु इत्यादावपि प्रतिषेधः इति उक्तं किल। अयं प्रतिषेधः न सूत्रोपारूढः इति आशंक्यते। कुतः इत्युक्तौ एतत् प्रकरणस्थाः सप्तमी निर्देशाः प्रथमार्धाः। बहुव्रीहौ इत्युक्तौ बहुव्रीहिः इत्यर्थः। बहुव्रीहिः सर्वनामसंज्ञकः न भवति इति। द्वन्द्वे च इत्यत्रापि एवमेव उक्तम् अस्माभिः। द्वन्द्वस्य सर्वनामसंज्ञा न भवति इति। एवञ्च बहुव्रीहेरेव सर्वनामसंज्ञा निषेधः लब्धः। एवञ्च वाच्यवृत्त्या असर्वाद्यन्तस्य विश्वप्रियादेः निषेधः कथं सिद्ध्यति। एवञ्च युष्मद्सु पितृसु इत्याद्यवस्थायां कथं युष्मदादेः सर्वनामसंज्ञा प्रतिषेधः सिद्ध्यति। अकच् प्रत्यये अकचः अभावश्च कथं सिद्ध्यति इति आशंका वर्तते। अत्रेदं समाधानं भाष्ये उक्तम्। अयं खल्वपि बहुव्रीहिरस्त्येव प्राथमकल्पिकः यस्मिन् ऐकपद्यं नाम एकार्थीभावः ऐकस्वर्यम् एकविभक्तित्वं च भवन्ति। अस्ति तादर्थ्यात् ताच्छब्द्यम्। बहुव्रीह्यर्थानि पदानि बहुव्रीहिः। तद्यत् तादर्थ्यात् ताच्छब्द्यं तस्येदं ग्रहणम्। यत् अलौकिक विग्रहवाक्यमस्ति युष्मद्सु पितृसु इति यत्र समासः प्रवर्तते तस्मिन् अलौकिक विग्रहे सोपि बहुव्रीहिः इति कृत्वा अप्रयोग समवायी यत् प्रक्रियावाक्यं नाम प्रयोगार्हता तस्य नास्तीत्याशयः तत्रायं प्रतिषेधः न बहुव्रीहौ इति प्रतिषेधः। प्रयोगार्हे लौकिके वाक्ये तु नायं निषेधः तस्य पृथगेव प्रयोगात् तादर्थ्याभावात्। अतएव भवद्भिः इदं द्रष्टव्यं। त्वकम्पिता यस्य सः इति लौकिक विग्रहवाक्ये तत्र सर्वनामसंज्ञा प्रवर्तते। सर्वनामसंज्ञा प्रयुक्त कार्याणि च कृतानि। तत् स्वतन्त्रं वाक्यं तत्र तु न निषेधः न प्रवर्तते। यदस्वतन्त्रं बहुव्रीह्यर्थ प्रतिपादकम् अलौकिक विग्रहवाक्यं तत्र युष्मद्सु पितृसु अस्मद्सु पितृसु इत्याद्यवस्थायाम् एवं विश्वप्रियाया इत्यादावपि
तत्र सर्वत्र अयं निषेधः प्रवर्तते। महाभाष्ये इदं न बहुव्रीहो इति सूत्रं प्रत्याख्यातम्। तत्र भाष्ये एवं वर्तते, गोनर्दीयस्त्वाहा अकच् स्वरौ तु कर्तव्यौ प्रत्यङ्गं मुक्तसंशयं त्वकत्पितृको मकत्पितृक इत्येव भवितव्यमिति। युष्मदुषु पितृषु इत्यवस्थायाम् अकच् प्रत्ययः इष्ट एव, तत्र सर्वनाम संज्ञा निषेधः नैव आवश्यकः। त्वकत्पितृकः मकत्पितृकः इत्येव साधु। अयि भोः, पाणिनि महर्षिणा न बहुव्रीहो इति सूत्रं रचितं। पाणिनि मते त्वत्कपितृकः मत्कपितृकः इति रूपे भवतः महाभाष्यकारेण पतंजलि मुनिना इदं सूत्रं प्रत्याख्यातं। पतंजलि महर्षि मते त्वकत्पितृकः मकत्पितृकः इति रूपे भवतः किं ग्राह्यं? पाणिनि मतं वा ग्राह्यं, पतंजलि मतं वा ग्राह्यं, किं ग्राह्यम् इत्युक्तौ यथोत्तरं हि मुनीनां प्रामाण्यम् इति। यथोत्तरं मुनीनां प्रामाण्यम् इति उक्तत्वात् अत्र भाष्यमतमेव स्वीक्रियते। तत्र स्वरः स्वाङ्ग षिटामदन्तानाम् इति आद्युदातत्वं, षिट् इति सर्वनाम विश्वप्रियाय इति सर्वनाम संज्ञा प्रयुक्त स्वरः तत्र भवति। अर्थात् विश्वशब्दस्य सर्वनाम संज्ञा निषेधः नास्ति। कुतः? न बहुव्रीहो इति सूत्रस्य प्रत्याख्यातत्वात् इति अन्ततः इदं सूत्रं महाभाष्ये प्रत्याख्यातम्। न बहुव्रीहो इति सूत्रे महाभाष्ये अन्ते इदं वार्तिकमस्ति, प्रतिषेधे भूतपूर्वस्योपसंख्यानम् इति। अबहुव्रीह्यर्थम् इदं वचनं, नाम बहुव्रीहि भिन्न समास विषये सर्वनाम संज्ञा सिद्ध्यर्थम् इदं वचनम् इति अस्माभिः ज्ञातव्यम्। प्रतिषेधे भूतपूर्वस्य उपसंख्यानम् इत्यस्ति वार्तिकम्। अर्थात् भूतपूर्वार्धक पूर्वाद्यन्तस्य समासस्य उपसंख्यानं कर्तव्यम्। कुत्र उपसंख्यानं? सर्वनाम संज्ञा प्रतिषेधे उपसंख्यानं कर्तव्यम्। अर्थात् तस्य सर्वनाम संज्ञा प्रतिषेधः वक्तव्यः। उदाहरणं मया दीयते। आढ्यः भूतपूर्वः, आढ्यपूर्वः इति समासः। तस्मै आढ्यपूर्वाय देहि इति। अत्र बहुव्रीहि समासः नास्ति, न बहुव्रीहो इति निषेधः न प्रवर्तते। अतः अत्र सर्वनाम संज्ञा निषेधस्य अभावे पूर्वशब्दस्य सर्वादिगण पठितत्वेन सर्वनाम संज्ञायां केन भवितव्यम्? आढ्यपूर्वाय देहि इति रूपेण भाव्यम्। अतः प्रतिषेधे भूतपूर्वस्य उपसंख्यानमिति वार्तिककारैः उक्तम्। एवञ्च आढ्यपूर्वाङ्ये इति स्थिते अत्रापि तेन वार्तिकेन सर्वनाम संज्ञा प्रतिषेधात् सर्वनाम्नस्मै इति सूत्रेण स्मायादेशः न भवति, आढ्यपूर्वाय इति रूपमेव भवति। वस्तुतः प्रतिषेधे भूतपूर्वस्य उपसंख्यानम् अनर्धकम् इति वार्तिककारैरेव उक्तम्। कुतः इत्युक्तौ पूर्वपरावर दक्षिणोत्तरापराधराणि व्यवस्थायाम संज्ञायाम् इति सूत्रं
अस्ति, गणसूत्रमस्ति, तत्र व्यवस्थायां सर्वनामसंज्ञा उक्ता, न चात्र व्यवस्था गम्यते। अत्र कयटेन उक्तं पूर्वादीनां व्यवस्था प्राधान्येन न गम्यते इति कयटेन प्रदीपे उक्तम्। अत्र हि पूर्वत्वम् आढ्यत्वस्य विशेषणम्। यथा अतिपूर्वाय इत्यत्र पूर्वार्धः अतिक्रान्तस्य इति पूर्वार्धस्य उपसर्जनत्वात् न भवति संज्ञा। तत्र पूर्वार्धः अतिक्रान्तस्य इति विग्रहे अतिपूर्वशब्दः समासः मयूरव्यंसकादित्वात् इति वक्तव्यम्। एवमेव नाम तत्र यथा पूर्वार्धस्य उपसर्जनत्वम् इति उक्तम्, एवं आढ्यः भूतपूर्वः आढ्यपूर्वः तस्मै आढ्यपूर्वाय देहि इत्यत्र प्रयोगकालरूपस्य अवधेः झटिति बोधेन यद्यपि व्यवस्था वर्तते इति भवद्भिः वक्तुं शक्यते, प्रष्टुं शक्यते, परन्तु पूर्वार्धस्य सर्वनामसंज्ञा न भवति उपसर्जनत्वात्। संज्ञोपसर्जनीभूतास्तु न सर्वादयः इति निषेधात्। अतः उपसर्जनत्वादेव सर्वनामसंज्ञा वारणं सिद्धम् इति कृत्वा अत्र सर्वनामसंज्ञा निषेधः नैव वक्तव्यः, प्रतिषेधे भूतपूर्वस्य उपसंख्यानमिति वार्तिकं नैव वक्तव्यम् इति न बहुव्रीहौ इति सूत्रस्थाः विषयाः मया विवृताः।